Rig Veda Samhita, Agni at the beginning. The Rig Veda begins with a vision of fire, establishing the first flame that opens the path between the earth and the heavens. Agni stands at the forefront as the mouth of the gods and the messenger who carries prayers from the earthly altar to the celestial realm. He is the mediator who abides in the sacrificial fire on earth, the lightning in the atmosphere, and the sun in the heavens. As the Purohita and Hotri, he is the one who calls the divine powers to the sacrifice, transforming what is given into a sacred passage. He is described as the Yajnasya Ketuhu, the banner of sacrifice that joins all planes of existence together. Through him, the fire that illumines the altar also illumines the human heart. Rigveda ಸಂಹಿತಾ ಪರಿಚಯ, ಆದಿ ಅಗ್ನಿಯ ಆವಾಹನೆ. ಸುಸ್ವಾಗತ ಸತ್ಯಾನ್ವೇಷಿಗಳೇ. ಇದು ಋಗ್ವೇದದ ಪರಮ ಪವಿತ್ರವಾದ ಮೊದಲ ಕ್ಷಣ, ಚೇತನವು ದಿವ್ಯ ಜ್ವಾಲೆಯ ಮೂಲಕ ಜಾಗೃತವಾಗುವ ಸುಸಮಯ. ಪ್ರಶಾಂತವಾದ ಅರಣ್ಯದ ಏಕಾಂತದಲ್ಲಿ ಮಹರ್ಷಿಗಳು ಪವಿತ್ರವಾದ ಅಗ್ನಿಯನ್ನು ಪ್ರಜ್ವಲಿಸಿ ಪೋಷಿಸುತ್ತಿದ್ದಾರೆ. ಈ ಅಗ್ನಿಯು ಕೇವಲ ಭೌತಿಕ ಜ್ವಾಲೆಯಲ್ಲ, ಇವರು ಲೋಕಗಳ ನಡುವಿನ ಸೇತುವೆ, ಇವರೇ ಹೋತೃ, ಮಾನವನ ಸಂಕಲ್ಪವನ್ನು ದೈವೀ ಲೋಕಕ್ಕೆ ತಲುಪಿಸುವ ದಿವ್ಯ ದೂತ ಇವರು. ಋಗ್ವೇದದ ಮೂಲಭೂತ ಸತ್ಯವು ಇಲ್ಲಿಂದಲೇ ಆರಂಭವಾಗುತ್ತದೆ. ಜ್ಞಾನವು ಕೇವಲ ಬೌದ್ಧಿಕ ಚಿಂತನೆಯಿಂದ ಉದಯಿಸುವುದಿಲ್ಲ, ಅದು ಜಾಗೃತವಾದ ಕ್ರಿಯೆ, ಅಚಲವಾದ ಶ್ರದ್ಧೆ ಮತ್ತು ಆಂತರಿಕ ಹಾಗೂ ಬಾಹ್ಯ ಅಗ್ನಿಗಳ ಏಕಕಾಲಿಕ ಪ್ರಜ್ವಲನದಿಂದ ಸಿದ್ಧಿಸುತ್ತದೆ. ಈ ಪ್ರಥಮ ಮಂಡಲದಲ್ಲಿ ನಾವು ಹೋತೃವನ್ನು ಪ್ರತಿಷ್ಠಾಪಿಸುತ್ತೇವೆ, ದಿವ್ಯಯಜ್ಞವನ್ನು ಆರಂಭಿಸುತ್ತೇವೆ ಮತ್ತು ವ್ಯವಸ್ಥಿತವಾದ ವೈದಿಕ ವಾಕಿನ ಪ್ರಥಮ ಉಚ್ಛ್ವಾಸವನ್ನು ಆಲಿಸುತ್ತೇವೆ. ಆ ನಿಶ್ಶಬ್ದ ಅರಣ್ಯ, ಪವಿತ್ರ ಯಜ್ಞವೇದಿ ಮತ್ತು ಸ್ಥಿರವಾದ ನೈವೇದ್ಯ, ಇವೆಲ್ಲವೂ ವೈದಿಕ ಚೇತನದ ಉದಯವನ್ನು ಪ್ರತಿಬಿಂಬಿಸುತ್ತವೆ. ಈ ಪವಿತ್ರ ಯಾತ್ರೆಯು ಇಲ್ಲಿಂದ ಪ್ರಾರಂಭವಾಗುತ್ತಿದೆ, ಪ್ರಥಮ ಕಿಡಿಯಿಂದ, ಪ್ರಥಮ ಪ್ರಾರ್ಥನೆಯಿಂದ ಮತ್ತು ಸತ್ಯದ ಪ್ರಥಮ ಜಾಗೃತಿಯಿಂದ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಅಗ್ನಿರೇ ಪುರೋಹಿತಂ ಯಜ್ಞಸ್ಯ ದೇವಮೃತ್ವಿಜಂ ಹೋತಾರಂ ರತ್ನಧಾತಮಂ ಅಗ್ನಿಃ ಪೂರ್ವೇಭಿರ್ಋಷಿಭಿರೇಭ್ಯೋ ನೂತನೈರುತ ಸ ದೇವಾಂ ಏಹ ರಕ್ಷತಿ. ಅಗ್ನಿನಾ ರಯಿಮಶ್ನವತ್ಕೋಷಮೇವ ದಿವೇ ದಿವೇ ಯಶಸಂ ವೀರವತ್ತಮಂ. ಅಗ್ನೇಯಂ ಯಜ್ಞಮಧ್ವರಂ ವಿಶ್ವತಃ ಪರಿಭೂರಸಿ ಸ ಯದ್ದೇವೇಷು ಗಚ್ಚತಿ. ಅಗ್ನಿರ್ಹೋತಾ ಕವಿಕ್ರತುಃ ಸತ್ಯಶ್ಚಿತ್ರಶ್ರವಸ್ತಮಃ ದೇವೋ ದೇವೇಭಿರಾಗಮತ್. ಯದಂಗದಾಸುಷೇ ತ್ವಮಗ್ನೇ ಭದ್ರಂ ಕರಿಷ್ಯಸಿ ತರೇತತ್ಸತ್ಯಮಂಗಿರಃ. ಉಪತ್ವಾಗ್ನೇ ದಿವೇ ದಿವೇ ದೋಷಾವಸ್ತದ್ಧಿಯಾ ವಯಂ ನಮೋ ಭರಂತಯೇಮಸಿ. ರಾಜन्तಮಧ್ವರಾಣಾಂ गोपामृतस्य दीदीविम् वर्धमानं स्वेदमे स नः पितेव सूनवेऽग्ने सूपायनो भव स च श्वानस्वस्तये. वायवायाहि दर्शते मे सोमा अलङ्कृताः तेषां पाहि श्रुधीहवम्. वायगुप्तेभिर्जरन्ते त्वामच्छाजरिताराः सुतसोमा अहर्विदाः. वायो तव प्रपृञ्चति धेनाजिगातिदासुषे पुरोची सोमपीतये. इन्द्रवायु इमे सुतामुपप्रयोभिरागतम्। इन्दवो वामुशन्तिः। वायविन्द्रश्च चेततः सुतानां वाजिनीवसु। तावायातमुपद्रवत्। वायविन्द्रश्च सुन्वत आयातमुपरिष्कृतम्। मक्ष्वीत्थाधियाररा मित्रं भुवे भूतदक्षं वरुणं च रिषादसम्। धियं घृताचीं साधन्ता। ऋतेन मित्रावरुणावृतावृतावृतस्पृशा। क्रतुं बृहन्तमासाथे। कवीना मित्रावरुणाद्विजाता पुरुक्षया। दक्षं दधाते अपसमम्। अश्विना यज्वरीरिषो द्रवत्पाणी शुभस्पती। पुरोभुजाजनस्य तम्। अश्विना पुरोदं ससानराशवीरया धिया। धिष्ण्यावनतं गिराः। दस्रा युवाकवः सुताना सत्या वृक्तबर्हिषः। आयातं रुद्रवर्तनी। इन्द्रायाहि चित्रभानो सुराजिवे त्वायवाः। अन्वेभिस्तना पूतासाः। इन्द्रायाहि धियेषितो विप्रजूतः सुतावतः। उपब्रह्माणि वाघताः। इन्द्रायाहि तूतूजानमुपब्रह्माणि हरिवः। सुदेदधिष्मनश्चनाः। सोमासश्चर्षणीधृतो विश्वे देवास आगता। दास्वांसो दाशुषः सुतम्। विश्वे देवासो अप्तुरः सुतमागन्ततूर्णयः। उस्राजीवस्वसराणि। विश्वे देवासो अश्विधजेहि मायासो अद्रुहाः। मेधं जुषन्तवह्नयः। पावकानः सरस्वती वाजेभिर्वाजिनीवती। यज्ञं वष्टु धियावसुः। चोदयित्री सुहृदानां चेतन्ती सुमतीनाम्। यज्ञं दधे सरस्वती। महो अन्नः सरस्वती प्रचेदयति केतुना। धियो विश्वा विराजति। सुरूपकृत्रुमूतये सुदुघाविव गोदुहे। जुहोमसिद्यविद्यवि। उपनः सवनागहि सोमस्य सोमपाः पिब। गोदायिद्रेवतो मदाः। अथा ते अन्तमानां विद्यामसुमतीनां। मानो अतिख्य आगहि। परेहि विग्रमस्तृतमिन्द्रं पृच्छाविपस्थितम्। यस्ते सखिभ्यावरम्। उदब्रुवन्तु नो निधो निरण्यतश्चिदारत। दधानागिन्द्रयिद्दुवाः। उत नः सुभगां हरिर्वोचेयर्दस्मकृष्टजाः। स्यामेदिन्द्रस्य शर्मणि। ये वासुमासवे भरयज्ञश्रियं प्रमादनम्। पदयन्मन्दयत्सकम्। अस्य पीत्वा सदक्रतो घनो वृत्राणामभवः। प्रावो वाजेषु वाजिनम्। तं त्वा वाजेषु वाजिनम् वाजयामः सदक्रतो। घनानामिन्द्रसातये। यो रायो ओमनिर्मान् सुबालः सुन्वतः सखा। तस्मादिन्द्राय गायत। आत्वेतानिषीदतीन्द्रो। विदतेन्द्रमभिप्रगायत। सखायस्तोमवाहसः पुरोगमम् पुरोणामीशानम् वार्याणाम् इन्द्रम् सोमे सचासुते। सखा नो योग आभूवत्सराये सपुरन्ध्याम् गमद्वाजेभिरासनाः। यस्य संस्थेन वृण्वते हरी समत्सु सत्रवः तस्मा इन्द्राय गायत। सुतपाव्ने सुताजिमे शुचयो यन्ति वीतये सोमासो दध्याशिरः। त्वम् सुतस्य पीतये सद्यो वृद्धो अजायथाः। इन्द्रज्येष्ठ्याय सुक्रतो आत्वा विशन्वासवः सोमास इन्द्रगिर्वणः। सन्ते सन्तु प्रचेतसे त्वाम् स्तोमा अविवृधन् त्वामुक्था शतक्रतो। त्वाम् वर्धन्तु नो गिराः। अक्षीतोतिस्तने दिवम् वाजमिन्द्रः सहस्रिणम् यस्मिन् विश्वानि पौंस्या। मानो मर्ता अभिद्रोहन्तनूनामिन्द्रगिर्वणः। ईशानो यवयावधम् युञ्जन्ति भ्रद्रमारुषम् चरन्तम् परितस्तुषाः। रोचन्ते रोचनादिवी युञ्जन्त्यस्य काम्या हरी विपक्षसारथे। सोना धृष्णो नृवाहसा केतुम् कृण्वन्न केतवे पेशो मल्या अपेशसे। समुषद्भिरजायथाः आदहस्वधामनु पुनर्गर्भत्वमेरिणे। दधानानाम यज्ञियम् वीरुचिदारुजग्नभिर्गुहाचिदिन्द्रवह्निभिः अविन्दमुश्रिया अनो देवयन्तो यथा मतिमच्छा विदद्वसुङ्गिराः। महामानोषतश्रुतम् इन्द्रेण संहिदृक्षसे सञ्जग्मानो अविभ्युषा। मन्दूसमानवर्चसा अनवद्यैरभिद्योभिर्मखः सहस्वदर्चति। गणैरिन्द्रस्य काम्यैः अतः परिज्मन्नागहि दिवो वा रोचनादधि। समस्मिन् वृञ्जते गिराः। वितो वा सातिमीमहे दिवो वा पार्थिवादधि। इन्द्रम् महो वारजसः। इन्द्रमिद्धासिनो बृहदिन्द्रवर्केभिरक्किनाः। इन्द्रम् वाणीरनूषत। इन्द्रयद्धर्योः स च सम्मिश्र आवचोयुजा। इन्द्रो वज्रीहिरण्ययाः। इन्द्रो दीर्घाय चक्षसा सूर्यम् रोहयद्गिरि। दिगोभिरद्रिमैरयत्। इन्द्रवाजेषु नोपसहस्रप्रधनेषु च उग्रभुग्राभिरोतिभिः। इन्द्रम् वयम् महाधन इन्द्रमर्भे हवामहे। युजम् वृत्रेषु वज्रिणम् स नो मृगन्नमुम् चरुम् सत्रादावन्नपावृधि। अस्मभ्यमप्रतिष्कुतः तुञ्जे तुञ्जेयमुत्तरे स्तोमा इन्द्रस्य वज्रिणाः। नविन्धे अस्य सुष्टुतिम् वृषा यूथे भवंसकः कृष्टीरीयर्त्योजसा। ईशानो अप्रतिष्कुतः एकश्चर्षणीनाम् वसूनामिरज्यति। इन्द्रः पञ्चक्षितीनाम्। इन्द्रम् वो विश्वतस्परिहवामहे जनेभ्यः। अस्माकमस्तु केवलः। येन्द्रसानसिं रजिं सजित्वानं सदासहम् परिशिष्टमूतये भर। नियेन मुष्टिहत्ययानि वृत्रारुणधामहै। गोदासोऽन्यर्वता इन्द्रत्वोदा सा भयं वज्रं घनादधीमहि। जयेम संयुधिस्पृधाः। वयं सूरेभिरस्तेभिरिन्द्रत्वया युजा वयम् सासह्याम वृतन्यतः। महा इन्द्रः परश्चनुमाहित्वमस्तु वज्रिणे। यौर्न प्रथिनाशवाः। समूहे वाज आसतनरस्तोकस्य सनीतौ। विप्रासो वाधियाजवाः। यः कुक्षिः सोमपादमः समुद्रयेव पिन्वते। गुर्वीराभो न काकुदाः। एवाह्यस्य सूनृता विरप्सी गोमतीमही। पक्वाशाखानदाशुषे। एवाहि ते विभूतय भूतय इन्द्रमावते। सद्यश्चित्सन्ति दाशुषे। एवाह्यस्य काम्यास्तोमबुद्धम् च संस्या। इन्द्राय सोमवीतये। इन्द्रे हिमस्यन्धसो विश्वेभिः सोमपर्वभिः। महाभिष्टिरोजसा। ये मेनं सृजता सुते मन्दिमिन्द्राय मन्दिने। चक्रिं विश्वानि चक्राये। मत्स्वादुषिप्रमन्दिभिस्तोमेभिर्विश्वदर्शने। स चैषु सवनेष्वा। असृग्रमिन्द्रते गिरः प्रजित्वामुदहासत। अजोषा वृषभम् पतिम्। सञ्चोदय चित्रमर्वाग्राध इन्द्रवरेण्यम्। असदित्ते विभुप्रभो। अस्मान् सुतत्र चोदयेन्द्रराजेरभस्वतः। सुविद्यं नयसस्वतः। सङ्गोम इन्द्रवाजवदस्मे पृथुस्रवो बृहत्। विश्वायुर्धेह्यक्षीतम्। अस्मे धेहि स्रवो बृहद्युम्नं सहस्रसातमम्। इन्द्रतारथिनीरिषाः। वसोरिन्द्रम् वसोपतिम् गीर्भिर्गृणन्त ऋग्मियम्। होमगन्तारमूतये। सुते सुतेऽन्योऽसे बृहद्बृहदये धरिः। इन्द्राय शोषमर्चति। गायन्ति त्वा गायत्र्योऽर्चन्त्यर्कमर्किणाः। ब्रह्माणस्त्वा सदक्रतवुद्ध्वंसमीव येमिरे। यत्सानोऽस्तानुमारोहद्भूर्यस्पष्टकर्त्वम्। तदिन्द्रो अर्थम् चेदति यूतेन वृष्णिरेजति। युक्ष्वा हि केशिना हरिवृषणाकक्ष्यप्रा। अथा न इन्द्रसोमपा गिरामुपसृतिम् चर। ये हि स्तोमाभिस्वराभिगृणीह्यारूप। ब्रह्म च नो वसो सचेन्द्रयज्ञम् च वर्धय। उक्थमिन्द्राय संस्यं वर्धनम् पुर्निष्षिधे। शक्रो यथा सुतेषु नो रारणः सख्येषु च। समित्सखित्वजीमहेतम् राजेतम् सुवीर्ये। स शक्रभुतनः सकदिन्द्रो वसुजयमानः। सुविवृतम् सुनिरजमिन्द्रत्वादातमित्यसाः गवामपव्रजम् वृधिकृष्वराधो अद्रिवः न हि त्वा रोदसी बुभेर्घायमानमिन्वतः देशः सर्वतीरपःसङ्गा अस्मभ्यम् धूनिः आश्रत्कर्णश्रुधीहवम् नो चिद्दधिष्व मे गिराः इन्द्रस्तोमामिमम् मम कृष्वा युजस्थिरन्तरम् विद्माहि त्वा वृषन्तमम् वाजेषु हवनश्रुतम् वृषन्तमस्य होमः भूतिम् सहस्रसातमा आतून इन्द्रकौशिकमन्दसारस्फुतम् पीब नव्यमायुः प्रसूतिरगृभी सहस्रसामृषिम् परित्वा गिर्वणो गिरा इमा भवन्तु विश्वताः वृद्धायुमनुवृद्धयो जुष्टा भवन्तु जुष्टयः। इन्द्रम् विश्वाविवृधन् समुद्रव्य च सङ्गिराः रथीतमम् रथीनाम् वाजानाम् सत्पतिम् पतिम् सख्येत इन्द्रवादिनो माभेमसवसस्पते त्वामभिप्रणोऽनुमोदेतारमपराजितम् पूर्वीरिन्द्रस्य रातयो न विदस्यन्त्यूतयाः यदीवाजस्य गोमदस्तोतृभ्यो मंहते मघम् पुराम् भिन्दुर्युवा कविरमीतौजा अजायत इन्द्रो विश्वस्य कर्मणो धर्ता वज्रीपुरुष्टुतः त्वम् बलस्य गोमतोपावरद्रिवो बिलम् त्वाम् देवा अभिभ्युषस्तुज्यमानास आविषुः तवाहम् शूररातिभिः प्रत्यायम् सिन्धुमावदन् उपादिष्टन्त गिर्वणो विजुष्टे तस्य कारवाः मायाभिरिन्द्रमायिनम् त्वम् सुष्ठमवादिरः विजुष्टे तस्य मेधीरास्तेषाम् सर्वांस्युत्तीरा इन्द्रमीशा नमोजसाभिस्तोमा अनूषत सहस्रम् यस्य रातय उत वासन्ति भूयसीः। अग्निम् दूतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निम् हवीमभिः हवन्त विस्पतिम् हव्यवाहम् पुरुप्रियम् अग्ने देवा इहावाहजज्ञानो वृत्तबर्हिषे असि होता नयीड्याः तां सतो विबोधय यदग्ने यासि दूत्यम् देवैरासत्सि बर्हिषि घृताहवनदीदिवः प्रतिष्मर्षदोदः अग्ने त्वम् रक्षस्विनाः अग्निनाग्निः समिध्यते कविर्गृहपतिर्युवा हव्यवाज्जुह्वास्यः कविमग्निमुपस्तुहि सत्यधर्माणमध्वरे देवमानीवचातनम् यस्त्वामग्ने हविष्पातिर्दूतम् देव सपर्यति तस्य स्म प्रापिता भव यो अग्निम् देववीतये हविष्मान् आविवासति तस्मै पावकमृळय स नः पावकदीदिवोऽग्ने देवा इहावह उपयज्ञम् हविश्च नः स नस्तवानाभरगायत्रेण नवीयसा रयम् वीरवतीमिषम् अग्ने शुक्रेण शोचिषा विश्वाभिर्देवहूतिभिः। इमम् स्तोमम् जुषस्वनः। सुसमिद्धो न आवह देवान् अग्ने हविष्मजे ओरः पावकयक्षी च मधुमन्तम् तनूनपाद्यज्ञम् देवेषु नः कवे अद्याक्रीणिहि वीतये नराशंसमिह प्रियमस्मिन् यज्ञमुपह्वये मधुजिह्वम् हविष्कृतम् अग्ने सुगतमेरते देवाङ्गीलितावह असि होतामनुर्हितः शृणीतबर्हिरानुषघृतपृष्ठम् मनीषिणः यत्रामृतस्य चक्षणम् विश्रायन्तामृतावृधो द्वारो देवीरसश्चताः अद्या नूनम् च जष्टमे नक्तोषासा सुपेशसास्मिन् यज्ञमुपह्वये इदम् नो बर्हिरासते तासु जिह्वामुपह्वये होतारावीर्या कवि यज्ञम् नो यक्षतामिमम् इला सरस्वती मही तिस्रो देवीर्मयो भुवाः बर्हिस्सीदन्त्वस्पृधाः इह त्वष्टारमग्रियम् विश्वरूपमुपह्वये अस्माकमस्तु केवलः अवसृजावनस्पते देव देवेभ्यो हविः प्रधातुरस्तु चेतनम् स्वाहा यज्ञम् कृणोतनेन्द्राय विद्वनो गृहे तत्र देवा उपह्वये ऐभिरग्ने सुभो गिरो विश्वेभिः सोमपीतये देवेभिर्याहि यक्षी च आत्मा कण्वा अघूषत विप्रते धियाः देवेभिरग्नागहि इन्द्रवायोर्बृहस्पतिम् मित्राग्निम् पूषणम् भगम् आदित्यान् मारुतम् गणम् प्रवोभ्रियन्त इन्दवो मत्सरामादयिष्णवाः द्रप्सामध्वश्च मूषदाः ईळते त्वामवस्य वः कण्वासो वृत्तबर्हिषः हविष्मन्तो अलङ्कृताः धृतपृष्ठा मनोयुजो ये त्वा वहन्ति वह्नयः आदेवान् सोमपीतये तान्यजत्रामृतामृधोऽग्ने पत्नीमतस्पृधि मध्वस्सु जिह्वपायय ये यजत्राययीभ्यास्ते ते पिबन्तु जिह्वया मधोरग्नेव षट्कृति आगीं सूर्यस्य रोचनाद्विश्वान् देवान् कोषर्बुधाः विप्रोहो देहवक्षति विश्वेभिः सोम्यम् मध्वग्न इन्द्रेण वायुना पिबा मित्रस्य धामभिः त्वम् होतामनर्हितोऽग्ने यज्ञेषु सीदसि सेमन्नो अध्वरम् यज युक्ष्वाह्यरुषीरथे हरितो देवरोहिताः ताभिर्देवान् इहावह इन्द्रसोमम् पिब ऋतुना त्वा विशन्तिन्दवः मत्सरारस्ततो मृतः मरुतः पिबत ऋतुना पोत्राद्यज्ञम् पुनीतन यूयम् हिष्टासु दानवः अभियज्ञम् गृणीहि नोऽग्नावो नेष्टः पिब ऋतुना त्वम् हि रत्नधा असि अग्ने देवा इहावह सादया योनिषु त्रिषु परिभूषपिब ऋतुना ब्राह्मणादिन्द्रराधसः पिबा सोममृतो तवेद्धि सख्यमस्तृतम्। युवम् दक्षम् धृतव्रतमित्रावरुणदूलभम् ऋतुना यज्ञमासाते। द्रविणोदाद्रवीणसो ग्रावहस्तासो अध्वरे यज्ञेषु देवमीवते। द्रविणोदाददातु नो वसो नियानि शृण्डिरे देवेषु तावनामहे। द्रविणोदाः पीपीषति जुहोतः प्रचतिष्ठत नेष्ट्राऋतुभिरिष्यत। यत्त्वा तुरीयमृतुभिर्द्रविणोदो यजामहे अधस्मानो दधिर्भव अश्विना विवदम् मधुरीत्यग्नि शुचिव्रता ऋतुना यज्ञवाहसा। गार्हवत्येन सञ्च ऋतुना यज्ञनीरसि देवान् देवयते यज। आत्वा वहन्तु हरयो वृषणम् सोमपीतये इन्द्रत्वा सूरचक्षसः। इमाधानाघृतस्नुवो हरी इहोपवक्षतः इन्द्रम् सुखतमेरसे। इन्द्रम् प्रातर्हवामह इन्द्रम् प्रयत्यध्वरे इन्द्रम् सोमस्य पीतये। उपनः सुतमागहि हरिभिरिन्द्रकेशिभिः सुते हित्वा हवामहे। सेवन्नस्तो ममागह्युपेदम् सवनम् सुतम् गौरो न त्रेषितः पीब। इमे सोमास इन्दवः सुदासो अधिबर्हिषि ता इन्द्रसहसे पिब। अयम् ते स्तोमो अग्र्यो हृदिस्पृगस्तु सन्तमः अथा सोमम् सुतम् पिब। विश्वमित्सवनम् सुतमिन्द्रो वदाय गच्छति वृत्रः सोमपीतये। सेमन्नः काममाप्रेण गोभिरश्वैः शतक्रतो स्तवामत्वा स्वाध्याः। इन्द्रावरुणयोरहं सम्राजोरवावृणे आनो मृळात ईदृशे। गन्ताराहि स्तोमसेहवम् विप्रस्य मावतः धर्ताराचर्षणीनाम् अनुकामम् तत्त्वयेषामिन्द्रावरुणराय तावाम्येतिष्ठमीमहे। युवाकुहिषीणाम् युवाकुसुमतीनाम् भूयामवाजदाम्नाम् इन्द्रः सहस्रदाम्नाम् वरुणः संस्यानाम् प्रगर्भवत्युक्थ्याः तयोरिदवसा वयम् सरेमहि च धीमहि स्यादुतप्ररेचनम्। इन्द्रावरुणवामहम् भुवे चित्राय राधसे अस्मान् सुजिग्युषस्कृतम्। इन्द्रावरुणनूनुवाम् शिषासन्दिषु धीष्वा अस्मभ्यम् शर्म यच्छतम्। प्रवामस्नोतु दुष्टुतिरिन्द्रावरुणयाम् भुवे यावृधासे सदस्तुतिम्। सोमानम् स्वरणम् कृणय ब्रह्मणस्पते कक्षीवन्तम् यौषिजः। यो देवान् यो अमीवहावसुवित्पुष्टिवर्धनः सरस्त्रिणक्तुजस्तुरः। मानः संसो अररुषो धूर्तिः प्रणङ्मत्यस्य रक्षाणो ब्रह्मणस्पते। सखा वीरो नरिष्यति यमिन्द्रो ब्रह्मणस्पतिः। सोमो हिनोति मर्त्यम् त्वं ब्रह्मणस्पते सोम इन्द्रश्च मर्त्यम्। दक्षिणावा त्वं ह्रसः। सदसस्पतिमद्भूतम् प्रियमिन्द्रस्य काम्यम् सनिम् मेधामयाशिषम् यस्मादृतेन सिद्ध्यति यज्ञो विपश्चितश्चन सधीनाम् योगमिन्वति आदृघ्नोति हविष्कृतिम् प्राञ्चम् वृणोत्यध्वरम् होत्रा देवेषु गच्छति नराशंसम् सुदृष्टममपश्यम् सप्रथस्तमम् दिवो न सद्ममकसम् प्रतित्यम् चारुमध्वरम् गोपीताय प्रभूयसे मरुद्भिरग्नागहि न हि देवो न मर्त्यो महस्तमक्रतुम् परः मरुद्भिरग्नागहि ये महो रजसो विदुर्विश्वे देवासो अद्रुहाः मरुद्भिरग्नागहि उग्रा अर्कमानृचुरणाधृष्टा समोजसा मरुद्भिरग्नागहि ये शुभ्रा घोरवर्पसः सुक्षत्रासो विसादसः मरुद्भिरग्नागहि येनाकस्याधीरोचने दिवि देवास आसते मरुद्भिरग्नागहि ययीं क्रयन्ति पर्वतान् तिरः समुद्रवर्णवम् मरुद्भिरग्नागहि आये तन्वन्ति रश्मिभिस्तिरः समुद्रमोजसा मरुद्भिरग्नागहि अभित्वा पूर्वपीतये सृजामि सोम्यम् मधु मरुद्भिरग्नागहि अयम् देवाय जन्मने स्तोमो विप्रेभिरासया अकारिरत्र धातमः यदिन्द्राय वचो युजातदक्षर्मनसा हरी समीभिर्यज्ञमासद तक्षन्ना सत्याभ्याम् परिज्ञानम् सुखम् रथम् तक्षम् धेनुम् सबर्दुघाम् युवाना पितरा पुनः सत्यमन्त्रादिजूयवाः विभवो विष्ट्यक्रत सम्भो मदासो अग्मतेन्द्रेण च मरुत्वता आदित्येभिश्च राजभिः उदत्यम् च मसन्नभन्तुष्टुर्देवस्य निष्कृतम् अकर्त चतुरः पुनः तेनो रत्नानि धत्तनत्रिरासाप्तानि संवते एकमेकम् सुषस्तिभिः अधारयन्तमह्नयो भजन्त सुकृत्यया भागम् देवेषु यज्ञियम् इहेन्द्राग्नी उपह्वजेतयोरिस्तोममुष्मसि सोमम् सोमपातमा ता यज्ञेषु प्रशंसतेन्द्राग्नी शुम्भता नरः ता गायत्रेषु गायत ता मित्रस्य प्रशस्तय इन्द्राग्नी ताः वामहे सोमपा सोमपीतये उग्रासन्ताहवामहमुपेदम् समानम् सुतम् इन्द्राग्नीयेह गच्छताम् ता महान् दासधस्पती इन्द्राग्नी रक्षा उज्जतम् अप्रजास्तं पत्रिणाः तेन सत्येन जागृतमधिप्रचेतुने पदे इन्द्राग्नी शर्म यच्छतम् रातर्युजा विबोधयाश्विनावेह गच्छताम् अस्य सोमस्य पीतये या सुरथा रथितमोभा देवादिविस्पृशा अश्विनाताः वामहे या वाङ्कसा। मत्यस्विना सूनृतावती तया यज्ञम् मिमिक्षतम् न हि वामस्ति दूरके यत्रा रथेन गच्छतः अश्विना सोमिनो गृहम् हिरण्यपाणिभूतये सवितारमुपह्वये सनेता देवता पदम् अपान्नपातमवसे सवितारमुपस्तुहि तस्य व्रतान्युष्मसि विभक्तारम् हवामहे वसोश्चित्रस्य राधसः सवितारम् नृचक्षसम् सखाय आनिषीदत सवितास्तोम्योऽरुणाः दाताराधांसि शुम्भति अग्ने पत्नीरिहावह देवानामुषतीरुप त्वष्टारम् सोमवीतये आग्ना अग्नजिहावसे होत्राम् यविष्ठभारतीम् वरोत्रीम् धिषणाम् वः अभिनो देवीरवसा वहः शर्मणा नृपत्नीः अच्छिन्नवत्रासजन्ताम् इहेन्द्राणीमुपह्वये वरुणानीम् स्वस्तये अग्नायीम् सोमपीतये महीद्यौः पृथिवी च न इमम् यज्ञम् मिमिक्षताम् विवृतान्नो भरीमभिः तयोरिद्धृतवत्त्वयो विप्रारिहन्ति धीतिभिः गन्धर्वस्य ध्रुवे पदे यो न पृथिवी भवानक्षरा निवेशनी यच्छा नः शर्म सप्रथाः अतो देवावन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदम् विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य माम् सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमम् पदम् सदा पश्यन्ति सूरयाः दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवांसः समिन्धते विष्णोर्यत्परमम् पदम् तीव्राः सोमासागह्याशीर्वन्तः सुता इमे वायोतान् प्रस्थितान् पिब उभा देवादिविस्पृशेन्द्रवायुः वामहे अस्य सोमस्य पीतये इन्द्रवायुमनोजुवा विप्राहवन्तभूतये सहस्राक्षाधियस्पती मित्रम् वयम् हवामहे वरुणम् सोमपीतये यज्ञानाभूतदक्षसा ऋतेन जावृता वृथा ऋतस्य ज्योतिषस्पती ता मित्रावरुणाहुवे वरुणः प्राविता भुवन् मित्रो विश्वाभिरूतिभिः करतान्नः सुराधसः मरुत्मन्तम् हवामह इन्द्रमा सोमपीतये सयोर्गणेन तृम्पतु इन्द्रज्येष्ठामरुद्गणा देवासः पूषराजयः विश्वे मम श्रुताहवम् हतवृत्रम् सूदानव इन्द्रेण सहसा युजा मानो दुःशंस ईशत विश्वान् देवान् हवामहे मरुतः सोमपीतये उग्राहि वृष्णीमातरः जयतामिव तन्यतुर्मरुतामेति धृष्णुया। यच्छुभम् याचना नरः। अस्काराद्विद्युतस्पर्यतो जाता आवन्तु नः मरुतो मृडयन्तु नः। आपोषम् चित्रपरिहितमाघ्रीणे धरुणम् दिवः आजानष्टम् यथा पशुम्। पूषा राजानमाघ्रीणिरपगूढम् गुहाहितम् अविन्दच्चित्रपरिहितम्। उतो समह्यमिन्दुभिष्टद्युक्ता अनुशेषीधत् गोभिर्यवन्न चर्कृषत्। अम्बयो यन्त्यध्वभिर्जामयो अध्वरीयताम् पृञ्जतेर्मधुनापयाः अमूर्यावुपसूर्येयाभिर्वासूर्यः सह सा नो हिन्वन्त्वध्वरम्। अपो देवीरुपह्वये यत्र गावः पिबन्ति नः सिन्धुभ्यः कर्त्वम् हविः। अप्स्वा अन्तरमृतमप्सुभेषजमपामुत प्रशस्तये देवा भवत वाजिनाः। अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा। अग्निम् च विश्वसम्भुवमापश्च विश्वभेषजीः। आपः प्रणीतभेषजम् वरूतम् तन्वे मम ज्योतिर्यम् दृशे। इदमापः यत्किञ्च दुरितम् मयि यद्वाहमभिरुद्रोह यद्वा सेपमुतानृतम्। आपो अद्यान्वचारिषम् रसेन समगस्महि पयस्वानग्नागहितम् मासम् सृजवर्चसा। सम्माग्ने वर्चसा सृजसम् प्रजया समायूषा। विद्युर्मे अस्य देवा इन्द्रो विद्यात् सहर्षिभिः। कस्य नूनम् कतमस्यामृतानाम् मनामहे चारु देवस्य नाम। को नामह्याधीतये पुनर्दात् पितरम् च दृशेयम् मातरम् च। अग्नेर्वयम् प्रथमस्यामृतानाम् मनामहे चारु देवस्य नाम। नो मह्याधीतये पुनर्दात् पितरम् च दृशेयम् मातरम् च। अभित्वा देवसवितरीशानम् वार्याणाम् सदा बन्धागमीमहे। यश्चिद्धित इत्था भगः समानः पुराणिनः अद्वेणो हस्तयोर्दधे। भगभक्तस्य ते भयमुदसे मतवावसा। मूर्धानम् राय आरभे। न हि ते क्षत्रम् न सहो न मन्यम् वयश्चरामि पतयन्त आपुः। नेमापो अनिमिषम् चरन्तीर्न एवातस्य प्रमिनन्त्यध्वम्। अबुध्ने राजा वरुणो मनस्योध्वम् स्तूपम् ददते भूतदक्षः। दीनास्तुरुपरि बुध्नयेषामस्मे अन्तर्निहिताः केतवः स्युः। पुरम् हि राजा वरुणश्चकारसूर्याय पन्थामन्वेतवावु। अपदेवादा प्रतिघातमेकरुतापवक्ता हृदया विधश्चित्। सदन्ते राजन् भिषजः सहस्रमुर्वीगभीरासो मतिष्ठे अस्तु। बाधस्वदूरे निर्देतिम्बराजैः कृतम् जिनेन प्रमुमुध्यस्मत्। अमीयरिक्षानिहीतास उच्चानक्तन्तदृश्रे गुहासिद्धिवेयुः। अदब्धानि वरुणस्य व्रतानि विचाकसश्चन्द्रमानक्तमेति। तत्त्वाया विब्रह्मणा वन्दमानस्तदास्ते यजमानो हविर्भिः। अहेलमानो वरुणेह बोध्यरूसम् समानाय प्रमोषीः। तदिन्नक्तम् तद्दिवामह्यमाहुस्तदयम् केतो हृद आविचष्टे। सुनस्ते भोजमह्वगृभीतः अस्मान् राजा वरुणो मुमोक्तु। सुनस्ते भोत्यह्वगृभीतस्तृष्वादित्यम् द्रुपदेषु बद्धः। अवैनम् राजा वरुणः सृज्याद्विद्वान् विमुमोक्तुपासान्। अवदेहेलो वरुण नमोऽभिनवयज्ञेभिरीमहे हविर्भिः। क्षयन्नस्मभ्यमसुरप्रचेता राजन्नेनाम् शिशिस्रतः कृतानि। उदत्तमम् वरुणपाशमस्मदवाधमम् विमध्यमाम् श्रथाय। अथा वयमादित्यव्रते तवानागसो अधीतये स्याम। यच्छिद्धिते विशो यथा प्रदेव वरुणम् व्रतम् विद्यवि मानावधाय हत्रवेजिलालस्य रीरधः माहृणानस्य मन्यवे। मृळीकाय ते मनोरथीरस्वन्दसन्दीतम् गीर्भिर्वारुणसीमहि। पराहि मे विमन्यवः पदम् दिवस्य इष्टये वयो नवसतीरुप। कदाक्षत्रश्रियम् नरमावरुणम् करामहे मृळीकायो ऋचक्षसम्। तदित्समानमासा देवेनम् दानः प्रयुच्छतः धृतव्रताय दासुषे। वेदायो वीराम् पदमन्तरिक्षेण पतताम्। वेदनामः समुद्रियाः वेदमासो धृतव्रतो द्वादश प्रजापतः। वेदायवुपजायते वेदवादस्य वर्तनि पुरोर्विश्वस्य बृहतः। वेदाये अध्यासते निषसादधृतव्रतो वरुणः पस्त्या आस्मा साम्राज्याय सुक्रतुः। अतो विश्वान्यद्भूतादिगित्वा अभिपश्यति कृतानि जगत्वा। स नो विश्वाहा सुक्रतुरादित्यः सुपथा करत्। प्रण आयूंषितारिषत् निर्भद्राविम् हिरण्ययम् वरुणो वस्तनिर्निजम्। परिस्पसो निषेदिने नयम् दित्सन्ति दित्सवो न दृह्वा नो जनानाम् न देवमभिमादयः। उत यो मानुषेष्वायसश्चक्रे असाम्या अस्माकमुदरेष्वा। परामेयन्ति भीतयोगाभो न गव्यूतीरनो इच्छन्तीरुचक्षसम्। तन्ववाचावहै पुनर्यतो मे मध्वाभृतम्। होरे रक्षदसे प्रियम् दर्शम् न विश्वदर्शकम् दर्शम् रथमधिक्षमि। एतायोषत मे गिराः इमम् मे वरुणश्रुधीहवमद्या च मृळय। त्वामवस्युराचके त्वम् विश्वस्य मेधिरदिवश्चग्मश्च राजसि। स यामानि प्रतिश्रुधि उरुत्तमम् मुद्धिनो विपासम् मध्यमम् श्रीत। अवाधमानि जीवसे वसिष्वाहिमीयेध्यवस्त्राण्योर्जाम् पते। सेमन्नो अध्वरम् यज निनो तावरेण्यस्पदाय विष्ठमन्माभिः। अग्ने दिवित्मतामचाः आयुष्मा सूनवे पिताभिर्यजत्यापये। सखा सख्ये वरेण्यः आनो बर्हिरिसादसो वरुणो मित्रो अर्यमा। सीदन्तु मनुषो यथा ऊर्जहोदरस्य नो मन्दस्व सख्यस्य च। इमा पुरुश्रुधीगिराः यच्छिद्धिशस्वतातना एवम् देवङ्गिजामहे। वे युद्धूयते हविः प्रियो नो अस्तु विस्मतिर्होता मन्द्रो वरेण्यः। प्रिया स्वग्नयो भयम् स्वग्नयो हि वार्यम् देवासो दधिरे च नः स्वग्नयो मनामहे। अथा न उभयेषाममृतमर्त्यानाम् सन्तु प्रशस्तयः। विश्वेभिरग्ने अग्निभिरिमम् यज्ञमिदम् वचाः शनोधाः सहसो यः। अश्वन्नत्मा वारवन्तम् वन्दध्या अग्निम् नमोभिः सम्राजम् तमध्वराणाम् सघानः सूनुः शवसा प्रगामा सुसेवाः मेध्वाम् अस्माकम् बभूयात्। स नो दूराच्चासाच्च निमर्त्यादघायोः पाहि समिद्विश्वायोः। इममूषत्वमस्माकम् सलिङ्गायत्रम् नव्यांसम् अग्ने देवेषु प्रबोधः। आनो भज परमेष्वावागेषु मध्यमेषु शिक्षावस्वो अन्तमस्य। विभक्तासि चित्रभानो सिन्धोरूर्मावुपाका सद्यो दासुषे क्षरसि। यमग्ने वृत्समर्त्यमभावागेषु यञ्जुनाः स्वयं तासस्वतीरिषाः। नकीरस्य सहन्त्यवर्येताकयस्य चित् वाजो अस्ति श्रवाय्याः। समाजम् विश्वचर्षणिरर्वद्भिरस्तु तरूता विप्रेभिरस्तु सनीता। जरा बोधतद्विविद्धि विषे विषे यज्ञियाय स्तोमम् रुद्राय ऋषीकम्। स नो महानिमानो धूमकेतुः पुरुश्चन्द्रः धिये वाजाय हिन्वतु। स रेवाम् इव विश्वजर्दैव्यः केतुः नः उक्थैरग्निर्बृहद्भानुः। नमो महद्भ्यो नमो अर्भकेभ्यो नमो युवभ्यो नम आसिनेभ्यः। यजामदेवान् यदि शक्नवाममाद्याय सस्सं समावीक्षिदेवाः। यत्र ग्रावा पृथुबुध्नभूर्ध्वो भवति सोतवे। उलूखलसुता नाम वेद्विन्द्रजल्गुलः। यत्र जघनाधिषवन्या कृता। उलूखलसुता नाम वेद्विन्द्रजल्गुलः। यत्र नार्यपच्यवमोपच्यवम् च शिक्षते। उलूखलसुता नाम वेद्विन्द्रजल्गुलः। यत्र मन्थाम् विभद्रते रश्मीयमीतमाजीव। उलूखलसुता नाम वेद्विन्द्रजल्गुलः। यच्चिद्धित्वम् गृहे गृह उलूखलकयुज्यसे। इह द्युमत्तमम् वद जयतामिव दुन्दुभिः। उतस्माते वनस्पते वातो विभात्यक्रमित्। अतो इन्द्राय पातवे सुनु सोममुलूखल। आयजीवायसात माताह्यो उच्चावीजद्भृतः। हरी इवान्धाम् शिवत्सदा। तानो अद्य वनस्पतिऋष्वा ऋष्वेभिः स्तोतृभिः। इन्द्राय मधुमत्सुतम् उच्छिष्टम् जम्बोर्भरसोमम् पवित्र आसृज। निधेहि घोरधित्वचि। यच्चिद्धि सत्यसोमपानासस्तायीवस्मसि। आतून इन्द्रसंशयगोष्वस्वेषु सुभ्रिषु सहस्रेषु तु भीमघ। क्षिप्रिन्वाजानाम् पते सचीवस्तव दंसना। आतून इन्द्रसंशयगोष्वस्वेषु सुभ्रिषु सहस्रेषु तु भीमघ। निष्वापयामि सौदृशा सस्तामबुध्यमाने। आतून इन्द्रसंशयगोष्वस्वेषु सुभ्रिषु सहस्रेषु तु भीमघ। ससन्धुत्यारातयो बोधन्तु शूररातयाः। आतून इन्द्रसंशयगोष्वस्वेषु सुभ्रिषु सहस्रेषु तु भीमघ। समिन्द्रगर्धभम् ऋणनुबन्तम् पापया भुजा। आतून इन्द्रसंशयगोष्मस्मेषु सभ्रिषु सहस्रेषु सुवीमघ। पतरादिकुण्डृणाच्या दूरम् वातोपनादधि। आतून इन्द्रसंशयगोष्मस्मेषु सभ्रिषु सहस्रेषु सुवीमघ। सर्वम् परिक्रोशम् जहि जम्भया गृहदास्वम्। आतून इन्द्रसंशयगोष्मस्मेषु सुभ्रिषु सहस्रेषु सुवीमघ। आभयन्द्रम् कृमिम् यथा वाजयन्तः शतक्रतुम् मंहिष्ठम् सिञ्च इन्दुभिः। शतम् वायः शुचीनाम् सहस्रम् भासमाशिराम्। एतो निम्नम् नरीयते संयन्मदाय सुष्मिण येनाह्यस्योदरे। समुद्रो नव्यशो दधे अयमूते समादसि कपोत इव गर्भधिम्। वचस्तश्चिन्नवोहसे स्तोत्रम् राधानाम् पते गिर्वाहो वीरजस्य ते। विभूतिरस्तु सूनृता ऊर्ध्वस्तिष्ठानभूतयेऽस्मिन् वाजे शतक्रतो। समन्येषु ब्रवावहै योगे योगे तमस्तरम् वाजे वाजे हवामहे। सखाय इन्द्रमूतये आघागमद्यतिस्रवः सहस्रिणीभिरूतिभिः। वाजेभिरुपनो हवम् अनुप्रत्नस्यौकसो हुवेतु विप्रतिन्नरम्। यन्ते पूर्वम् पिता हुवे तं त्वा वयम् विश्वभारासास्महे पुरुहूत। सखे वसोजऋतृभ्यः अस्माकम् शिप्रणीनाम् सोमपाः सोमपाम्नाम् सखे वज्रिन् सखीनाम् तथा तदस्तु सोमपाः सखे वज्रिन् तथा कृणु। यथा पुष्पशेष्टये रेवतीर्नः सधमाद इन्द्रे सन्तु दुविवाजाः। क्षुमन्तो याभिर्वदेम आघत्वा वान्मनाप्तस्तोतृभ्यो धृष्णवियानः। ऋणो रक्षन्न शक्योः आयद्दुवः सदक्रतवाकामम् जरित्रेणा। ऋणो रक्षन्न सचीभिः सस्वदिन्द्रः पोक्रोदद्भिर्जिगाजनानदद्भिः शाश्वदद्भिर्धनानि। सनो हिरण्यरथम् दंसना वाञ्छनः सनिता सनगे सनोदात्। आश्वीनामस्वावत्येषायातम् सवीरया गोवर्धस्वा हिरण्यवत्। समानयो जनो हि वाम् रसोदस्रावमर्त्यः। समुद्रे अश्विनेयते ज्ञाभ्यस्य मूर्धनि चक्रम् रथस्य ये मधुः। परिद्यामन्यदीयते कस्तमुषः कथः प्रिये भुजे मर्तो अमर्त्ये। कन्नक्षसे विभावरि वयम् हि ते अमन्मह्यारापरागात्। अश्वेन चित्रे अर्षि वन्देभिरागहिवाजेभिर्दुहितर्तिवः। अस्मे रयम् निधारय त्वमग्ने प्रथमो अङ्गीरार्षिर्देवो देवानामभवः शिवः सखा। तव व्रते कवयो विद्मना पशो जायन्त मरुतो भ्राजादृष्टयः। त्वमग्ने प्रथमो अङ्गीरस्तमः कविर्देवानाम् परिभूषसि व्रतम्। विभुर्विश्वस्मै भुवनाय मे धीरोद्विमाता सयुः कदिधाचीदाय मे। त्वमग्ने प्रथमो मातरिश्वन आविर्भवसुक्रतूया विवस्वते। अरे जेताम् रोदसी होद्रवोर्ये सघ्नोर्भारमयजो महोवासो। त्वमग्ने मनवेद्यामवासयः पुरोरवसे सुकृते सुकृत्तरः। स्वात्रेण यत्पित्रोर्मुच्यसे पर्यात्मा पूर्वमनयन्नापरम् पुनः। त्वमग्ने वृषभः पुष्टिवर्धन उद्यतसृजे भवसि श्रवाय्याः। याभूतिम् परिवेदावषट्कृतिमेकायुरग्ने विश आविवाससि। त्वमग्ने वृजिनवर्तनिम् नरम् शक्मन् विवर्षि विदधे विचर्षणे। यः शूरसाता परिदग्ने धने दभ्रेभिश्चित्समृताहंसि भूयसः। त्वम् तमग्ने अमृतत्वमुत्तमे मर्तम् दधासि श्रवसे दिवे दिवे। यस्तादृशान उभयाय जन्मने मयः कृणोषि प्रजा च सूरये। त्वम् नो अग्ने सनये धनानाम् यशसम् कारुम् कृणुहि स्तवानः। विद्यामकर्मावसानवेन देवैर्द्या वा पृथिवी प्रावदम् नः। त्वम् नो अग्ने मित्रोरुपस्थ देवो देवेष्वनवद्यजाग्रीभिः। अनुकृद्बोधिप्रमतिश्च कारवे त्वम् कल्याणवसु विश्वमोपीषे। त्वमग्ने प्रमतिस्त्वम् पितासीनस्त्वम् वायस्कृत्तव जामयो भयम्। तम् पारायः सदिनस्तम् सहस्रिणः सुवीरम् यन्ति व्रतपामादाभ्य। त्वामग्ने प्रथममायुमायवे देवागन्वन्नहोषस्य विस्पतिम्। इलामगन्वन्मनोषस्य सासनीम् पितुर्यत्पुत्रो मम कस्य जायते। त्वम् नो अग्ने तव देव वायुभिर्मघो नो रक्षतन्वश्च वन्द्य। राजातोकस्य तनयेकवामस्य निमेषम् रक्षमाणस्तव व्रते। त्वमग्ने यज्ञवे वायुरन्तरो निषङ्गाय चतुरक्षयुध्यसे। यो रातहव्यो यथायसे गिरेस्तिन्मन्त्रम् मनसा वनोषितम्। त्वमग्नपुरुषंसाय बाधते स्वार्हं यत्रेऽग्नः परमम् वनोषितते। आध्रस्य यत्प्रमतिरुच्यते पिता प्रभागंसास्य प्रतिशो विदुष्टरः। त्वमग्ने प्रयतदक्षिणम् नरम् वर्मेव स्यूतम् परिभासि विश्वताः। स्वादक्षद्मायो वसतौ स्यो न कृज्जीवजातम् यजते सोपमादिवः। इममग्ने शरणिम् मे मृडो न इममध्वानम् यमगामधूरात्। आभिः पिता प्रमदि सोम्यानाम् भ्रमीरसृषिगन्मर्त्यानाम्। मनुष्वदग्ने अङ्गिरस्वदङ्गिरो इयादिवत्सदने पूर्ववच्छूचे। अच्छयाह्यावहादी व्यञ्जनमासादय बर्हिणि यक्षीणप्रियम्। एतेनाग्ने ब्रह्मणा वा वृधस्वशक्ती वा यत्ते चकृमाविदा वा। उदरप्रणेष्वलिवस्यो अस्मान् सन्नसृजसुभक्त्या वाजवत्या। इन्द्रस्य नु वीर्याणि प्रवोचम् जानी चकारप्रथमानि वज्री। अहन्न हिमन्वपस्तदर्धप्रवक्षणा अभिनत्पर्वतानाम्। अहन्न हिम् पर्वते शिश्रिजानम् त्वष्टास्मै वज्रम् स्वर्यम् प्रदक्ष। वास्रायैव धेनवस्यन्तमाना अञ्जः समुद्रमवजग्मुरापाः। रायमाणो वृणीत सोमन्त्रिकद्रुकेष्वविवत्सुतस्य। आसायकम् मघवा दत्तवज्रमहन्नेनम् प्रथमजामहीनाम्। यदिन्द्राहन् प्रथमजामहीनामान् मायिनाममीनाः प्रोतमायाः। आत्सूर्यम् जनयन्त्यामुषासम् तादीत्रासत्रम् न किला विवित्से। अहम् रत्नम् रत्नरम्यम् समिन्द्रो वज्रेण महता वधेन। गन्धांसीव कुलीसेनाविभृग्नाहि सयत उपवृक्पृथिव्याः। अयोध्येव धर्मदाहि जुह्वे महावीरम् तु विबाधवृजीषम्। नाकारीतस्य समृतिम् वधानाम् संवृजानाः पिपिष इन्द्रसत्त्वः। अपादहस्तो अमृतम् यदिन्द्रमास्य वज्रमधिकारौ जघान। वृष्णो वज्रः प्रतिमानम् बुभूषम् वरुत्रा वृत्रा सगत्यस्तः। नगर्णभिन्नमभुजासयानम् मनोरुहानादीयन्त्यापाः। याश्चिद्वृत्रोपाहिना पर्यतिष्ठत्ता सामहि वत्सुधस्वीर्बभूव। नीचावाया अभवद्वृत्रपुत्रेन्द्रो अस्या अभवधग्जभार। उत्तरासूरधरः पुत्र आसीद्दानुस्तये सहवत्सानधेनुः। अधिष्ठन्तीनामनिवेशनानाम् काष्ठानाम् मध्ये निहितम् शरीरम्। वृत्रस्य निण्यम् विचरम् चापो दीर्घन्तमाशयदिन्द्रशत्रुः। दासपत्नीरहि गोपाधिष्ठन्निरुद्धा आवः पणिनेव गावाः। अपाम्बिलमपीहितम् यदासीद्वृत्रम् च घन्वामभवद्वभार। अस्यो वारो अभवस्तदिन्द्रसृगे यत्त्वा प्रत्यहम् देवयेकाः। अजयोगा अजयस्सूरसो मम वासयः सप्तमे सप्तसिन्धून्। नास्मै विद्युन्नतम् यतुःसीषे धनयाम्मिहमकीरद्भ्रातुरिम् च। इन्द्रश्च यज्जुयुधा ते अहिश्चोता परीभ्यो मघवा विजिज्ञे। अये जातारङ्गमापश्य इन्द्रहृदि यत्ते जघृषोऽभिरगच्छत्। न वाचयम् न पतिम् च स्रवन्ति श्येनो न भीतो अजरो रजांसि। इन्द्रो यातो वासितस्य राजा समस्य च शृङ्गिणो वज्रबाहुः। ते दुराजा क्षयति चर्षणीनामलान्ननेमिः परिता बभूव।